भाषा शिक्षण में आपका हार्दिक स्वागत है। पिछले पाठ में हमने यदि, तरही इस शब्द का विशेष रूप से अभ्यास किया। इस पाठ में हम उसका पुनर्स्मरण करेंगे और कुछ नूतन अंशों का अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। वयं पूर्वतनपाठे यदि तर्हि इत्येतम् अंशं ज्ञातवन्तः। इदानीं तस्मिन् विषये किञ्चित् अभ्यासं कुर्मः। यदि स्वास्थ्यम् इच्छति तर्हि योगासनं करोतु। भवन्तः वाक्यं वदन्ति वा? भवान् वदति? यदि भवती मे गृहम् आगच्छति तर्हि अहं मोदकान् ददामि। समीचीनम्। यदि तपः करोति तर्हि मोक्षं प्राप्नोति। यदि शिक्षकः आगच्छति तर्हि अहं नमामि। समीचीनम्। यदि उत्सवः अस्ति तर्हि अहं नूतनं वस्त्रं धरामि। अहं 10 वादने निद्रां करोमि। 10 वादने निद्रां करोमि। 6 वादने उत्तिष्ठामि। अहं 10 वादनतः 6 वादनपर्यन्तं निद्रां करोमि। भवान् कदा निद्रां करोति? अहं रात्रौ 9 वादनतः 5 वादनपर्यन्तं निद्रां करोमि। उत्तमम्। भवान् कदा निद्रां करोति? अहं 10 वादनतः 5 वादनपर्यन्तं निद्रां करोमि। समीचीनम्। अहं 5 वादनतः 6 वादनपर्यन्तम् अध्ययनं करोमि। भवान् कदा अध्ययनं करोति? अहं 6:30 9:30पर्यन्तम् अध्ययनं करोमि। समीचीनम्। भवती कदा क्रीडति? अहं 5:30 वादनतः 7 वादनपर्यन्तं क्रीडामि। अत्युत्तमम्। भवती कदा क्रीडति? अहं सायंकाले 4 वादनतः 5 वादनपर्यन्तं क्रीडामि। भवती कदा अध्ययनं करोति? अहं 7 वादनतः 9 वादनपर्यन्तं पाठं पठामि। उत्तमम्। भवती कदा अध्ययनं करोति? अहं 7 वादनतः 8 वादनपर्यन्तम् अध्ययनं करोमि। उत्तमम्। तः पर्यन्तम् एतस्य अर्थं भवन्तः ज्ञातवन्तः। तद्विषये एकम् अभ्यासं कुर्मः। अत्र रमेशस्य दिनचर्या अस्ति। 5 वादनं 6 वादनं योगासनं। रमेशः 5 वादनतः 6 वादनपर्यन्तं योगासनं करोति। वदन्ति भवन्तः? रमेशः 7 वादनतः 7 वादनपर्यन्तम् अध्ययनं करोति। रमेशः 7 वादनतः 8 वादनपर्यन्तं स्नानं करोति। रमेशः 8 वादनतः 8 वादनपर्यन्तं पूजां करोति। रमेशः 8 वादनतः 8 वादनपर्यन्तं जलपानं करोति। रमेशः 8 वादनतः 10 वादनपर्यन्तं गृहकार्यं करोति। रमेशः 10 वादनतः 4 वादनपर्यन्तं विद्यालयं गच्छति। रमेशः 5 वादनतः 6 वादनपर्यन्तं क्रीडति। रमेशः 7 वादनतः 8 वादनपर्यन्तम् अभ्यासं करोति। रमेशः 8 वादनतः 9 वादनपर्यन्तं भोजनं करोति। रमेशः 10 वादनतः 5 वादनपर्यन्तं निद्रां करोति। समीचीनम्।
अन्यानि अपि वाक्यानि वदामि। सोमवासरतः शनिवासरपर्यन्तं विद्यालयः अस्ति। फेब्रुवरी मासतः मे मासपर्यन्तं घर्मकालः अस्ति। अहं मंगलवासरतः शुक्रवासरपर्यन्तं व्रतं करोमि। भवान् वाक्यं वदति। मम सोमवासरतः मंगलवासरपर्यन्तं संस्कृतकक्षा अस्ति। उत्तमम्। मम सोमवारतः शनिवासरपर्यन्तं परीक्षा अस्ति। सोमवासरतः पुनः वदतु। सोमवासरतः शनिवासरपर्यन्तं परीक्षा अस्ति। समीचीनम्। मम सोमवासरतः बुधवासरपर्यन्तं नृत्यकक्षा अस्ति। विद्यालये गुरुवासरतः शनिवासरपर्यन्तं स्पर्धा अस्ति। समीचीनम्। अन्यत्र अपि एतस्य उपयोगः भवति। यथा भारतदेशः कन्याकुमारीतः काश्मीरपर्यन्तम् अस्ति। हिन्दूमहासागरतः हिमालयपर्वतपर्यन्तम् अस्ति। कर्नाटक एक्सप्रेस बेंगलूरुतः देहली पर्यन्तं गच्छति। ज्ञातवन्तः खलु? हिंदी में जिस अर्थ में से तक का प्रयोग किया जाता है उसी अर्थ में तह पर्यंतम का प्रयोग किया जाता है। अब हम एक दृश्य देखेंगे जिसमें तह पर्यंतम शब्दों का बार बार उपयोग किया गया है। धन्यवादः। पुनर्मिलामः। रामलाला, रामलाला कुत्र अस्ति? आगत श्रीमन्। जानाति कः समयः? कुत्र गतवान्? 5:30 एतावत् कालपर्यन्तं किं कुर्वन् आसीत्? अत्रैव आसं श्रीमन्। बहिः अनृतं मा वदतु। कदा कार्यालयम् आगतवान्? 9:30। ततः किं कृतवान्? स्वच्छतां कृतवान्। कदा? 9:30तः 10:00 स्वच्छतां कृतवान्। ततः 10:00तः 11:30 पत्राणि परिशीलितवान्। ततः किं कृतवान्? ततः 11:30 चायपानार्थं गतवान्। ततः कदा आगतवान्? 12:15 तन्नाम 11:15 12:15 अपि चायं पीतवान् वा? ततः किं कृतवान्? 12:15तः 2:00 पत्राणाम् उत्तरं लिखितवान्। 2:00तः 3:00 भोजनविरामः। तदा भोजनं कृतवान् खलु? आम् सत्यम्। 3:00तः 4:00 स्वस्थाने एव निद्रां कृतवान्। न हि श्रीमन्। जानामि भोः। ततः 4:15तः 5:00 पत्राणि सञ्चिकासु स्थापितवान्। साधु साधु। 4:30तः 5:30 उद्याने विहारं कृतवान्। तथा नैव श्रीमन्। सर्वमपि जानामि। श्वः आरभ्य अहमेव परिशीलयिष्यामि। 9:30तः 5:00 भवान् किं किं करोति इति अहमेव परीक्षां करोमि। यदि आलस्यं दर्शयसि तर्हि उद्योगात् निष्कासयामि। गच्छतु। भवत्सु प्रतिदिनं योगासनं के कुर्वन्ति? अहं करोमि। भवान् करोति? अन्ये करोमि। भवान् करोति? अहं न करोमि। न करोति? अवश्यं करोतु। अद्यारभ्य प्रतिदिनं योगासनं करोतु। भवान् करोति? अहमपि न करोमि। तर्हि अद्यारभ्य मास्तु, श्वः आरभ्य योगासनं करोतु। अद्य आरभ्य, श्वः आरभ्य, अद्य आरभ्य भवन्तः किं किं कुर्वन्ति? वदन्तु। अहम् अद्य आरभ्य सम्यक् पठामि। समीचीनम्। अहम् अद्य आरभ्य अधिकं न क्रीडामि। अहम् अद्य आरभ्य ध्यानं करोमि। पुनः वदतु। अहम्
अद्य आरभ्य ध्यानं करोमि। अहम् अद्य आरभ्य ध्यानं करोमि। अहम् अद्य आरभ्य ध्यानं करोमि। उत्तमम्। अहम् अद्य आरभ्य सत्यं वदामि। समीचीनम्। अहम् अद्य आरभ्य आलस्यं त्यजामि। उत्तमम्। अहम् अद्य आरभ्य स्तोत्रं पठामि। समीचीनम्। अहम् अद्य आरभ्य पाठं पठामि। उत्तमम्। अहम् अद्य आरभ्य प्रार्थनां करोमि। उत्तमम्। अहम् अद्य आरभ्य प्रतिदिनं व्यायामं करोमि। अहम् अद्य आरभ्य योगासनं करोमि। पुनः वदतु। अहम् अद्य आरभ्य योगासनं करोमि। अहम् अद्य आरभ्य योगासनं करोमि। अहम् अद्य आरभ्य योगासनं करोमि। समीचीनम्। पाठयामि, भवन्तः वदन्तु। अद्य आरभ्य, अद्य आरभ्य, श्वः आरभ्य, श्वः आरभ्य, परश्वः आरभ्य। परश्वः आरभ्य, एकवारं वदन्तु। अद्य आरभ्य, श्वः आरभ्य, परश्वः आरभ्य। समीचीनम्। आज से, कल से इस अर्थ में अद्य आरभ्य, श्वः आरभ्य इन शब्दों का प्रयोग कर सकते हैं। चमसः, अहं चमसं ददामि। अहम् अर्जुनस्य कृते चमसं ददामि। अहम् अर्जुनस्य कृते चमसं ददामि। सुधाखण्डः, सुधाखण्डं ददामि। अहं यतीन्द्रस्य कृते सुधाखण्डं ददामि। कार्यानम्, अहं कार्यानं ददामि। अहं जयन्तस्य कृते कार्यानं ददामि। अहं जयन्तस्य कृते कार्यानं ददामि। अहं जयन्तस्य कृते कार्यानं ददामि। दूरवाणी, अहं विदिशायाः कृते दूरवाणीं ददामि। विदिशायाः कृते दूरवाणीं ददामि। पत्रिका, अहं पत्रिकां ददामि। अहं शार्वर्याः कृते पत्रिकां ददामि। शार्वर्याः कृते पत्रिकां ददामि। भवन्तः मम कृते किं किं यच्छन्ति? जयन्तः ददातु। अहं भवत्याः कृते ददामि। अर्जुनः ददातु। अहं शिक्षिकायाः कृते चमसं ददातु। पुनः वदतु। अहं शिक्षिकायाः कृते चमसं ददामि। समीचीनम्। विदिशा ददातु। अहं भवत्याः कृते दूरवाणीं ददामि। समीचीनम्। अहं भवत्याः कृते पत्रिकां ददामि। जयन्तः, जयन्तस्य कृते। विदिशा, विदिशायाः कृते। शार्वरी, शार्वर्याः कृते। मित्रं, मित्रस्य कृते। एवम् अहं शब्दं वदामि, भवन्तः कृते योजयन्तु। अस्तु वा? जयन्तः, जयन्तस्य कृते, अर्जुनः, अर्जुनस्य कृते, यतीन्द्रः, यतीन्द्रस्य कृते, लेखकः, लेखकस्य कृते, विदिशा, विदिशायाः कृते, चैत्रा, चैत्रायाः कृते, शार्वरी, शार्वर्याः कृते, पार्वती, पार्वत्याः कृते, हर्षिता, हर्षितायाः कृते, मालती, मालत्याः कृते, शमन्तः, शमन्तायाः कृते, शमन्तः, शमन्तस्य कृते। मालती, मालत्याः कृते, गौरी, गौर्याः कृते, शार्वरी, शार्वर्याः कृते, शालिनी, शालिन्याः कृते, भारती, भारत्याः कृते, नदी, नद्याः कृते, घटी, घट्याः कृते,
इदानीम् एकम् अभ्यासं कुर्मः। लता गोपालः मधुरं ददाति। लता गोपालस्य कृते मधुरं ददाति। वदन्तु। लता गोपालस्य कृते मधुरं ददाति। लता शिक्षकस्य कृते पुस्तकं ददाति। लता ममतायाः कृते वदतु। लता ममतायाः कृते टिप्पणीं ददाति। लता पुष्पायाः कृते सूचनां ददाति। लता भगिन्याः कृते लता भगिन्याः कृते धनं ददाति। लता श्रीमत्याः कृते उपायनं ददाति। लता मित्रस्य कृते सन्देशं ददाति। पुनः लता मित्रस्य कृते सन्देशं ददाति। वदन्तु। लता मित्रस्य कृते सन्देशं ददाति। उत्तमम्। माता पुत्रस्य कृते किं किं ददाति? वदन्ति। वदन्तु। माता पुत्रस्य कृते किं किं ददाति? माता पुत्रस्य कृते मोदकं ददाति। समीचीनं। माता पुत्रस्य कृते वात्सल्यं ददाति। उत्तमं। माता पुत्रस्य कृते सुधाखण्डं ददाति। समीचीनं। माता पुत्रस्य कृते पुस्तकं ददाति। माता पुत्रस्य कृते क्षीरं ददाति। माता पुत्रस्य कृते औषधं ददाति। अत्र वदन्तु। माता पुत्रस्य कृते नवनीतं ददाति। समीचीनं। माता पुत्रस्य कृते घृतं ददाति। घृतं वदतु। पुनः वदतु। माता पुत्रस्य कृते घृतं ददाति। समीचीनं। माता पुत्रस्य कृते स्नेहं ददाति। समीचीनं। माता पुत्रस्य कृते क्रीडनकं ददाति। उत्तमं। माता पुत्रस्य कृते प्रीतिं ददाति। समीचीनं। माता पुत्रस्य कृते क्षीरं ददाति। उत्तमं। देवः भक्तस्य कृते किं ददाति? भक्तस्य कृते वरं ददाति। एकैकः वदतु। देवः किं ददाति? देवः भक्तस्य कृते आशीर्वादं ददाति। उत्तमं। देवः भक्तस्य कृते मोक्षं ददाति। समीचीनं। देवः भक्तस्य कृते वरं ददाति। देवः भक्तस्य कृते इष्टार्थं ददाति। देवः भक्तस्य कृते ज्ञानं ददाति। समीचीनं। देवः भक्तस्य कृते आशीर्वादं ददाति। समीचीनं। देवः भक्तस्य कृते कृपा ददाति। कृपां ददाति। कृपां ददाति। समीचीनं। गुरुः शिष्यस्य कृते किं ददाति? गुरुः शिष्यस्य कृते विद्यां ददाति। गुरुः शिष्यस्य कृते विद्यां ददाति। इदानीं भवन्तः वदन्तु। कस्य कृते किं यच्छन्ति? जयन्तस्य कृते फलं ददामि। समीचीनम्। अहं सिद्धार्थस्य कृते मधुरं ददामि। अहं कश्यपस्य कृते पत्रं ददामि। समीचीनम्। अहं मित्रस्य कृते लेखनीं ददामि। उत्तमम्। अहम् अजयस्य कृते आम्रफलं कदलीफलं च ददामि। समीचीनम्। अहं तेजसस्य कृते फलं ददामि। समीचीनम्। अहं चैत्रायाः कृते करवस्त्रं ददामि। उत्तमम्। अहं सहोदरस्य कृते फलपुष्पं ददामि। समीचीनम्। अहम् अग्रजायाः कृते कण्ठहारं ददामि। उत्तमम्। अहं सख्यायाः कृते पादकन्दुकं ददामि। अहं सख्याः कृते वदतु। सख्याः कृते पादकन्दुकं ददामि। उत्तमम्। अहं मम सख्याः कृते पत्रिकां ददामि। उत्तमम्। अब आप जान गए होंगे कि जब किसी को कुछ देंगे तो जिसको दिया जाता है उस शब्द के साथ कृते शब्द का उपयोग करते हैं और शब्द का षष्ठी विभक्ति रूप के आगे कृते जोड़ दिया जाता है। जैसे रामः रामस्य कृते, मनोजकुमारः मनोजकुमारस्य कृते, अनिता अनितायाः कृते, चान्दिनी चान्दिन्याः कृते। भवतः नाम किं? मम नाम सुशान्तः।
सुशान्तः आगच्छतु। अहं यथा करोमि भवान् तथा करोतु। अस्तु। सुशान्तः अहं यथा करोमि तथा करोति। अहं लिखामि। विदिशे आगच्छतु। अहं यथा लिखामि तथा लिखति वा? आम्। लिखतु। अहं यथा लिखामि तथा विदिशा लिखति। चैत्र उत्तिष्ठतु। अहं यथा वदामि तथा भवती करोति वा? अस्तु। शिरः स्पृशतु। कण्डूयनं करोतु। उपनेत्रं सम्यक् करोतु। कर्णं स्पृशतु। उपविशतु। अहं यथा वदामि तथा चैत्र करोति। कालिदासः यथा काव्यं लिखति तथा कोऽपि न लिखति। यथा कालिदासः काव्यं लिखति तथा कोऽपि न लिखति। यथा चित्रकारः चित्रं लिखति तथा कः लिखति? यथा चैत्र अभिनयं करोति तथा यतीन्द्रः न करोति। यथा तथा। अहं वाक्यद्वयं वदामि। भवन्तः यथा तथा योजयन्तु। अस्तु वा? रमा गीतं गायति। गीता अपि गायति। यथा रमा गीतं गायति तथा गीता अपि गायति। भीमः खादति। कृष्णः न खादति। वदन्तु। यथा भीमः खादति तथा कृष्णः न खादति। सुरेशः चित्रं लिखति। रमेशः अपि चित्रं लिखति। यथा सुरेशः चित्रं लिखति तथा रमेशः अपि चित्रं लिखति। नर्तकी नृत्यं करोति। भवती करोति। यथा नर्तकी नृत्यं करोति तथा भवती नृत्यं करोति। समीचीनम्। अब आप लोग समझ चुके होंगे कि जैसे वैसे इस अर्थ में यथा तथा शब्द का प्रयोग किया जाता है। इदानीम् एकं सुभाषितं शृणुमः। यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः चित्ते वाचि क्रियायां च महताम् एक रूपता यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः चित्ते वाचि क्रियायां च महताम् एक रूपता महताम् एक रूपता। इदानीं श्रुतस्य सुभाषितस्य तात्पर्यम् एवम् अस्ति। लोके विविधाः जनाः भवन्ति, सज्जनाः दुर्जनाः च। सज्जनानां
विचारः यः भवति सः एव वाणी, सा एव वाणी भवति। यथा विचारः भवति तथा वाणी भवति। यथा वाणी भवति तथा तेषां व्यवहारः भवति। ते यथा चिन्तयन्ति तथैव वदन्ति, यथा वदन्ति तथैव व्यवहारे आचरन्ति। अतः सज्जनानां विचारः, वाणी अनन्तरं व्यवहारः च समानाः भवन्ति। एतदेव सज्जनानां लक्षणम् अस्ति। यह सुभाषित का तात्पर्य यह है, सत्पुरुषों का जो मन में होता है वही वाणी में होता है, जो वाणी में होता है वही काम में होता है। मन में, वाणी में और काम में उनका समान रूप होता है। धन्यवादः। नमो नमः।